अथदेव्यप्रादशमापनस्तोत्रं न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चावानं ध्यानं तदपि च न जाने स्तुतिकथा न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातस्त्वदनुसरणं क्लेशहरणम् विधेरज्ञानेन द्रविण विरहेणा लसतया विधेयाशक्यत्वा तव चरणयोर्याच्युतिरभूत् तदेतच्छन्ताव्यं जननि सकलोद्धारिणि शिवे पुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरला परं तेषां मध्ये विरलतरलोऽहम् तव सुत मदीयोयं त्यागः समुचितमिदं नो तव कुपोत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मातस्तव चरणसेवा नरचिता न वा दत्तं देवे द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मयि निरुपमं पुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्तादेवा विविधविदशेवा कुलतया मया पञ्चासीतेरधिकमपनीते तु वयसि इदानीं चेन्मातस्तव यदि कृपा नापि भविता निरालं बोलं यामि शरणं श्वपाको जल्पाको भवति मधुपाकोपमगिरा निरातङ्कोरङ्को विहरति चिरं कोटिकनकै तवापर्णे कर्णे विशति मनुवर्णे फलमिदं जनको जानीते जननि जपनीयं जपविदौ चिताभस्माले पो गरलमशनं दिक्पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपति कपाले भूतेशो भजति जगदीशैकपदवीम् भवानि त्वत्पाणिगृहणपरिपाटीफलमिदं न मोक्षस्याकाङ्क्षा भव विभवाञ्चापि च न मे न विज्ञानापेक्षा सुखेच्छापि न पुनः अत स्वां संयाचे जननि जननं यातु मम वै मृडानि रुद्राणि शिव शिव भवानीति जपत नाराधिताशविधिना विविधोपचारैः किं रक्षिन्तनपरेण कृतं वचोभि श्यामे त्वमेव यदि किञ्चन मयियनाथे धत्से कृपामुचितं परमं तवैव आपत्सुमग्नस्मरणं त्वदीयम् करोमि दुर्गे करुणार्भवेसि नेतच्छडत्वं मम भावयेथा क्षुधार्तिशार्तां जननि स्मरन्ते जगदं बिचेत्रमन्त्र किमपरिपूर्णकरुणास्ति तेन्मये अपराधपरं परा परं न माता समुपेक्षते श्रुतं मत्समा पापकी नास्ति पापाग्नि त्वत्समान हि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु इति श्रीशङ्कराचार्यविरचितम् देव्यपरादक्षमापनस्तोत्रं सम्पूर्णम्